ओम नमो भगवते रुद्राजा ओम नम नमस्ते रुद्रमयवक्तोदिशवे नमः नमस्ते अस्तु सन्वने वाभ्यामतते नमः यादिशुस्यवतमाशिवं भगवते धनुः असौजस्ताम्र अरुणभुत बभ्रुस्वमङ्गलः ये चेमाकं मित्रा अपितादिक्षुस्तुता सहस्रशो वैशागम्भेण धीमहे असव्यावसत्पतिनीलग्रीवविलोहितः उदयनं गोपादृशन्नदृशन्नतः हर्यः उदयनं विश्वाद्भूतानि स दृष्ट्वा मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षादमेरुषे अधो दे अस्य सत्त्वानमहन्तेभ्योऽकरं नमः नमञ्च तन्मनस्त्वामुभजोराग्नियोर्ध्याम् यास्त दे हस्तैषवः पराता भगवोप अवदत्यधनस्त्वकम् दहस्राक्षसते सुधे निषेर्यशल्याणाम् तथा शिवो नः सुमना भव विद्यन्धनः कपर्धिनो विशल्यो बाणवागुम्त अनेशन्नस्येषव आभुरस्य निषङ्गतिः या देहे तुरुमेडुस्त्वमहस्ते बभूवते धनुः तदास्मान् विश्वतस्त्वमधिक्ष्मदापरिम्भुज नमस्ते अस्त्वायुधा दाना तदाय दृष्टवे उभाभ्याम् तते नमो बाहुभ्याम् तव सन्मने हरिते सन्मन एतस्मान् विरणक्त विश्वतः अधो दशतिस्तव अरे अस्मन्निधे हिता शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय सदम्बकाय त्रिपुरान्तकाय एकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युम् ददाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनाम् ज्योतिषाञ्छपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतजे नमो नमस्तुञ्जराश्रीमदेवसीनाम् पतजे नमो नमो बद्धसादृत्याभिनेन्दानाम् पतजे नमो नमो हरिकेशादोपवेदने पुष्पानाम् पतजे नमो नमो भवस्य हैत्येजगदाम् पतजे नमो नमो रुद्राय तथाभिने क्षेत्राणाम् पतजे नमो नमस्ताय अन्त्यादपनानाम् पतजे नमो नमो रोहितादस्थपतजे वृक्षाणाम् पतजे नमो नमो मन्त्रिणे वाणिताय कक्षाणाम् पतजे नमो नमो भवन्तदे वारिवस्मदादिषधीनाम् पतजे नमो नमवत्सेर्घोषाय बन्धयते पत्नीनाम् पतजे नमो नमः कृत्स्नवीता दधावते सत्मनाम् पतजे नमः नमः सहमालादिनव्याधिन आव्याधिनीनाम् पतजे नमो नमः कृतुभाजनशङ्गिणे स्तेनानाम् पतजे नमो नमो निशङ्गिणे पुष्कराणाम् पतजे नमो नमो वन्दते परिवन्दते सत्तादूनाम् पतजे नमो नमो निशरवे परिचराजान्यानाम् पतजे नमो नमस्कारे नमो नमः श्रीमद्भवनक्रन्थरभ्यः नमो नमः आदन्बानेभ्यः प्रतिदधानेभ्यश्च वा नमो नमः आदिक्षभ्यश्च वा नमो नमः विद्यभ्यश्च वा नमो नमः आसीनेभ्यश्च वा नमो नमः ృత్సపదిభ్యశ్చ వా నమో నమో భ్రాతేభ్యో వ్రాతపదిభ్యశ్చ వా నమో నమో గణేభ్యో గణపతిభ్యశ్చ వా నమో నమో విరూపేభ్యో విశ్వరూపేభ్యశ్చ వా నమో నమో మహత్యాయ క్షుల్లకేభ్యశ్చ వా నమో నమోరథిభ్యో రథేభ్యశ్చ వా నమో నమోరథేభ్యః రథపతిభ్యశ్చ వా నమో నమః సేనాభ్య సేనాభ్యశ్చ వా నమో నమః క్షత్రభ్యః సంగ్రహేత్రభ్యశ్చ వా నమో నమస్తక్షభ్య రథకారేభ్యశ్చ వా నమో నమః కులాలేభ్యః కర్మారేభ్యశ్చ వా నమో నమః ముందిష్టేభ్య విషాదేభ్యశ్చ వా నమో నమః శకృద్భ్య ధాన్వకృద్భ్యశ్చ వా నమో నమః మృగేభ్యస్మనిభ్యశ్చ వా నమో నమః స్వాభ్య స్వపరిభ్యశ్చ వా నమః ఓం నమో భవాదిత రుద్రాదిత నమః సర్వాదిత పశుపతయే చ నమః నీలగ్రీవాదిత శితికంఠాదిత నమః కపద్భ్యనే సంయుక్తకేశాదిత నమః సహస్రాక్షాదిత స
Satatan Bane, Tanama, Girisha, Yusipisha, Tanama, Tustama, Tesham, Tanama, Taspai, Tarama, Tanama, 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 Rutai, Tasamrat, Hane, Tanama, Grida, the Prasama, the Tanama, Asaveta, Jira, the Tanama, Say, Pirai, the Say, Tanama, Yanama, Skyaja, the Bip Yaja, Nama, the Sky, the Ganista, Tanama. Or Vadayita, Paradayita, Namadhyamayita, Pagalbhayita, Namadhyanyayita, Vithnayayita, Namasabhyayita, Pratisaryayita, Namadhyamyayita, Kshamyayita, Namavarvaryayita, Kadyayita, Namaslokhyayita, Kshamyayita, Namavanyayita, Kakshyayita, Namaslavayita, Pratishlavayita, Namakasushenayita, Surudhayita, Namasurayita, Abhindadeta, Namavarmaneta, Varudhaneta, Namavarmaneta, Kavadaneta, Namasurudhayita, Shrutasenayita, Namadunduk Jayita, Hanangayita, Namadrustaveta, Pramasayita, Namadundayita, Prahitayita, Namadisangane, Jesu Timadeta, Namaste, Sneshavetayita, Namaspajitayita, Sudhanmaneta, Namasrutyayita, Vatyayita, Namakatyayita, Nephyayita, Namasudyayita, Saraskyayita, Namonatyayita, Vaisandayita, Namakukyayita, Vatyayita, Namamekhyayita vityatyayita namadhidhrijayita tapyayita namavatyayita reshmidayita namavastapyayita vastupayita Arom hara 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 namasomayita rudrayita namasthamrayita arunayita namasinghayita Pasupatajeta namabugrayita bhimayita namahagrevathayita durevathayita namahandreta haniyaseta namavrukshayabhyo harikeshayabhyo namastharayita namasimhavayita majabhavayita namasinkarayita majaskarayita namasivayita Sivatarajita, Namastir Jai, the world Jai, the Rama Parijadi, the Varijadi, the Rama Sadaranai, the Sadaranai, the Rama Hadarijadi, the Namayiranjaya, the Prabhatyaya, the Namakikam, the Naya, the Kshayanaya, the Namakabarthineja, Pulasade, the Namogosthyaya, the Krishyaya, the Namastalpyaya, the Gayaya, the Namakkatyaya, the Gahuvareshthaya, the Maha, The Vyayatra, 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 the Vyayatra,
ये अन्येषु पविध्यन्ति पात्रेषु भुवतो जनानाम्।
Tatsam jara pranemahe jatam jiknada jato jiknapatane daivete spustiras punaha vartham jagata bhesadam sanna astrat vipade sam chadushpade om sam dushyam de shantihi sahasradirusha purushaha sahasrakshas sahasrabhad sabhamim vishpata vritma atyatishtatva sangulam purushade vedagum sarva yadbhogam yadchabhavya utamratatvaskeshanaha yadannena girohati yetavanusya mahimani atasthajagascha purushaha padosya vishpabhutani tripadasya amrutam divi त्रिपादोर भवदेव पुरुषः पादोस्येह भवात् पुनः तथा विश्वं जक्रामतो शासनानसने अभि अस्मात् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमि मथ पुरः यत्पुरुषेण हविषा देवा जक्नमतन्वत वसन्तो अस्यासीदाज्यो ग्रीष्मयुत्मः शरद्धभिः सप्तास्यासन् परिषदः त्रिः सप्त समिधः कृताः देवादित्यज्ञौ तन्वानाः अबद्धन् पुरुषम् वसुम् तम् यज्ञम् बर्हिषि प्रवुक्षण्णा पुरुषम् जातमकृतः तेन देवा अजुन्त साध्यारुषजश्च ते तस्मात्यज्ञात् सर्वहुतः सम्भृतम् वृषदाज्ञौ असोगस्तागुश्चक्रे वादुप्याना आरण्यान् ग्राम्याश्च ते तस्माद्यज्ञात् सर्वहुतः रुचः सामानि जग्मिरे छन्दागंसजग्मिरे तस्मात् यतस्तस्मादजाजताम् तस्मादस्मादजाजन्ताम् ये केचोभजाजतः गावोः जग्मिरे तस्मात् तस्माज्जाता अजावजः यत्पुरुषम् यतधुः कदिधाव्यकल्पजन्न मुखम् किमस्य कौ बाहुः तागोरोपादावुच्यते ब्राह्मणास्य मुखमासीत बाहूराजन्यः कृतः पुरो ततश्च तत्त्वै स्यः पथ्याकम् सूत्र अजाजत चन्द्रमा मनसोज्जातः चक्षो सूर्य अजाजत मुखादिन्द्रश्चाग्निश्च प्राणाद्वाजवजाजत नाभ्या आसीदन्तरिक्षम् शीर्ष्णाद्यौ समवर्तत पथ्याम् भोमृतिसश्रोत्रात् तथा लोकागो अकल्पजन् वेदाहमेतो पुरुषम् महान्तम् आदित्यवर्णौ तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वा अभिपदन् यथास्ते धाता पुरस्ताच्चमुदाजहार चक्रप्न विद्वान् वदि सस्तमस्रः तमेवम् विद्वान् अमृतरिह भवति नान्यःपन्धा अजनाज विद्यते यज्ञेन यज्ञमजसन्तदेवाः तानि धर्माणि प्रथमान्यासन्न ते हनाकम् महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भोधः पृथिव्यैरसाच्च विश्वकर्मणः समवत्पदाति तस्य पश्चा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृतरिह भवति आन्यस्पन्धा विद्यते जनाज प्रजापतिश्चरति गर्भे अन्तः अजाजमानो बहुधा विजाजते तस्य धीराः परिजानन्ति जोनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमोरुचादब्राह्मदे ऋतम् ब्राह्मम् जनयन्तः देव अग्रे तदब्रवन् यस्मैवम् ब्राह्मणो विद्यात् तस्य देवः असन्वसे स्त्रियश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि लोको अश्विनौ व्यात्तम् मनिषाणाम् अमम् मनिषाणा सर्वमो मनिषाणा तत्संयोरा प्रणेमहे गातो जज्ञाद गातो जज्ञपतजे द
ಸ್ವಸ್ಥಿರಮಾನುಷೇಭ್ಯಸ್ತದ್ವಿಪದೆ ಸಂಚುಷ್ಪದೆ ಓಂ ಶಾಂತಿ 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 ಸಹನಾಭವತು ಸಹನಾಭವತು ಸಹನೌ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂಕರವಾವಹೈ ತೇಜಸ್ವಿನಾವಧೀತಮಸ್ತು ಮಾವಿದ್ವಿಷಾವಹೈ ಓಂ ಶಾಂತಿ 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 ಸಹನಾಭವತು ಸಹನೌ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂಕರವಾವಹೈ ತೇಜಸ್ವಿನಾವಧೀತಮಸ್ತು ಮಾವಿದ್ವಿಷಾವಹೈ ಓಂ ಶಾಂತಿ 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 ನಮೋ ಬ್ರಹ್ಮಣೆ ನಮೋ ಅಸ್ಮಗ್ನೇ ನಮೋ ಪೃಥಿವ್ಯೈ ನಮ ಔಷಧೇಭ್ಯಃ ನಮೋ ವಾಚೇ ನಮೋ ವಾಜಸ್ಪತಯೇ ವಿಷ್ಣವೇ ಬೃಹತೇ ಕರೋಮಿ ಓಂ ಶಾಂತಿ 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 ನಮೋ ವಾಚೇ ಜಾಚೋದಿತಾ ಜಾಚಾನುದಿತಾ ವಾಚೇ ನಮೋ ನಮೋ ವಾಜಸ್ಪತಯೇ ವಿಷ್ಣವೇ ಬೃಹತೇ ಕರೋಮಿ ಓಂ ಶಾಂತಿ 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 ಸಪರಿವಾರ ಸಮೇತ ಸಕಲ ದೇವೀ ದೇವತಾದೀ ನಮೋ ನಮಃ ಶ್ರೀ ಅಭಜಾಂಜನೇಯ ಸ್ವಾಮಿನೇ ನಮಃ ಯಥಾಶಕ್ತಿ ಪರಿಪೂರ್ಣಾಭಿಷೇಕಂ ಸಮರ್ಪಯಾಮಿ ಆಪೋ ಹಿಷ್ಟಾಮ ಜಾಭವಸ್ಥಾನವೋ ಅರ್ಚೇ ಧಾತನ